श्रीमद् रामायणे सुन्दरकाण्डे त्रयोदशः सर्गः। विमानात् सुसंक्रम्य प्राकारं हरिपुङ्गवः हनुमान् वेगवानासीत् यथा विद्युद्गणान्तरे। सम्परिक्रम्य हनुमान् रावणस्य निवेशनम् अदृष्ट्वा जानकीं सीताम् अब्रवीत् वचनं कपिः। भूयिष्ठं लोलिता लङ्का रामस्य चरता प्रियं। न हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां। पल्वलानि तटाकानि सरांसि सरितस्तदा। नद्योऽनुपवनान्ताश्च दुर्गाश्च धरणीधराः। लोलिता वसुधा सर्वा न तु पश्यामि जानकीम्। इह सम्पातिना सीता रावणस्य निवेशने। आख्याता कृष्णराजेन न च पश्यामि ताम् अहम्। किं नु सीता तवैदेही मैथिली जनकात्मजा। उपतिष्ठेत विवशा रावणेन हृता बलात्। क्षिप्रमुत्पततो मन्ये सीताम् आदाय रक्षसः। बिप्यतो रामबाणानाम् अन्तरा पतिता भवेत्। अथवा ह्रियमाणायाः पतिः सिद्धनिषेविते। मन्ये पतितमार्याया हृदयं प्रेक्ष्य सागरं। रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तं जीवितमार्यया। उपर्युपरि वा नूनं सागरं क्रमतस्तदा। विवेष्टमाना पतिता समुद्रे जनकात्मजा। आहो क्षुद्रेण चानेन रक्षन्ति शीलमात्मनः। अबन्धुर्भक्षिता सीता रावणेन तपस्विनी। अथवा राक्षसेन्द्रस्य पत्नीभिरसितेक्षणा। अदुष्टा दुष्टभावाभिः भक्षिता सा भविष्यति। सम्पूर्णचन्द्रप्रतिमं पद्मपत्रनिवेक्षणं रामस्य ध्यायति वक्त्रं। पञ्चत्वं कृपणागता हा राम लक्ष्मणेत्येवं हायोध्ये चेति मैथिली। विलप्य बहुवैदेही न्यस्तदेहो भविष्यति। विलप्य बहुवैदेही न्यस्तदेहा भविष्यति। अथवा निहिता मन्ये रावणस्य निवेशने। नूनं लालप्यते सीता पञ्जरस्ते वशारिका। जनकस्य सुता सीता रामपत्नी सुमध्यमा। कथमुत्पलपत्राक्षी रावणस्य वशं व्रजेत्। विनष्टा वा प्रणष्टा वा मृता वा जनकात्मजा। रामस्य प्रियभार्यस्य न निवेदयितुं क्षमं। निवेद्यमाने दोषः स्यात् अनिवेदने। कथं नु खलु कर्तव्यं विषमं प्रतिभाति मे। अस्मिन्नेवं गते कार्ये प्राप्तकालं क्षमं च किं भवेदिति मतं भूयो हनुमान् प्रविचारयत्। यदि सीतामदृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति। ममेदं लङ्घनं व्यर्थं सागरस्य भविष्यति। प्रवेशच्चैव लङ्काया राक्षसानां च दर्शनं। किं मां वक्ष्यति सुग्रीवो हरयो वा समागताः। किष्किन्धां समनुप्राप्तं तौ वा दशरथात्मजौ
गत्वा तु यदि काकुत्स्थं वक्ष्यामि परमप्रियं न दृष्टेति मया सीता ततस्त्यक्षति जीवितं परुषं दारुणं क्रूरं तीक्ष्णमिन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तं तु कृच्छ्रगतं दृष्ट्वा पञ्चत्वगतमानसं वृषानुरक्तो मेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् मृतान् समीक्ष्यात न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञः सत्यसन्धश्च सुग्रीवप्लवगाधिपः रामं तथागतं दृष्ट्वा ततस्त्यक्षति जीवितं दुर्मना व्यथिता दीना निरानन्दा तपस्विनी पीडिता भद्रशोकेन रुमा त्यक्षति जीवितं वालिजेन तु दुःखेन पीडिता शोककर्षिता पञ्चत्वं च गतेराग्नि तारापि न भविष्यति माता पित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽभ्यङ्गदः कस्मात् धारयिष्यति जीवितं भर्तृजेन तु दुःखेन अभिभूता वनौकसः शिरांसभिः हनिष्यन्ति तलैर्मुष्टिभिरेव च सान्त्वनानुप्रदानेन मानेन च यशस्विना लालिता कपिराजेन प्राणां त्यक्षन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडाम् अनुभविष्यन्ति समेत्य कपिकुञ्जराः सपुत्रदारा सामात्या भद्रुव्यसनपीडिताः शैलाग्रेप्यपतिष्यन्ति समेत्य विषमेषु च विषमुत्पन्दनं वापि प्रवेशं ज्वलनस्य वा उपवासम् अथो शस्त्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसां सोऽहं नैव गमिष्यामि किष्किन्धां नगरीमितः न च शक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मय्यगच्छति सेहस्ते धर्मात्मानौ महारथौ आशयातौ धरिष्येते वानराच्च मनस्विनः हस्तदानो मुखादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि यद्दृष्ट्वा जनकात्मजा सागरानुपजे देशे बहुमूलफलोदके चितां कृत्वा प्रवेक्ष्यामि समिद्धम् अरणीसुदम् उपविष्टस्य वा सम्यग् लिङ्गिनं साधयिष्यतः शरीरं भक्षयिष्यन्ति वायसा स्वपदानि च इदं महर्षिभिर्दृष्टं निर्यानम् इति मे मतिः सम्यगावप्रवेक्ष्यामि न चेत् पश्यामि जानकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्रियं मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेतप्रतिगमिष्यामि तामदृष्ट्वा सितेक्षणां यदीदप्रतिगच्छामि सीताम् अनधिगम्यताम् अङ्गदः सगतैः सर्वैः वानरैर्न भविष्यति विनाशे बहवो दोषाः जीवन् भद्राणि पश्यति
तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति संगमः। एवं बहुविधं दुःखं मनसा धारयन् मुहुः नाद्यगच्छत्तदा पारं शोकस्य कपिकुञ्जरः। ततो विक्रममासाद्य धैर्यवान् कपिकुञ्जरः रावणं वा वधिष्यामि दशग्रीवं महाबलं। काममस्तु हृता सीता प्रत्याचीर्णं भविष्यति। अथ वैनं समुक्षिप्य उपर्युपरि सागरं रामो योपहरिष्यामि पशुं पशुपतेरिव इति चिन्तां समापन्नः सीतामनधिगम्यतां ध्यानशोकपरीतात्मा चिन्तयामास वानरः। यावत् सीतां हि पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः। सम्पाति वचनाच्चापि रामं यत्यानयाम्यहम् अपश्यन् राघवो भार्यां निर्दहेत् सर्ववानरान्। इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः। अशोकवनिका चेयं दृश्यते या महाद्रुमा इमाम् अभिगमिष्यामि न हीयं विचिता मया। वसून् रुद्रां सदादित्यान् अश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः। जित्वा तु राक्षसान् सर्वान् इक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय यथा सिद्धिं तपस्विने। समुहूर्तम् इव ध्यात्वा चिन्ता विक्रदितेन्द्रियः उददिष्टत् महातेजा हनुमान् मारुतात्मजः। नमोऽस्तु रामाय स लक्ष्मणाय देवी च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्गमरुद्गणेभ्यः। नमोऽस्तु रामाय स लक्ष्मणाय देवी च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्गमरुद्गणेभ्यः। सतेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वा समालोक्य ह्यशोकवनिकां प्रति स गत्वा मनसा पूर्वम् अशोकवनिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः। ध्रुवं तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका चिन्त्या सर्वसंस्कारसंस्कृता। रक्षिणश्चात्रविहिता नूनं रक्षन्ति पादपान्। भगवानपि सर्वात्मा नातिक्षोभं प्रभाति वै। संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवासर्षिगणास्त्विह ब्रह्मा स्वयंभूर्भगवान् देवा चैव दिशन्तु मे। सिद्धिम् अग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् वरुणः पाशहस्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानौ मरुदः सर्व एव च। सिद्धिं सर्वाणि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये यदृष्टा पतिगोचराः। तदुन्नसं पाण्डुरदन्तमौव्रणं शुचिस्मितं पद्मपलाशलोचनं द्रक्ष्ये
तदार्यावदनं गतान्वहं प्रसन्न आराधिपतुल्यदर्शनं क्षुद्रेण पापेन नृशंसकर्मणा सुदारुणा अलङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपदेत्यसा भवेत् क्षुद्रेण पापेन नृशंसकर्मणा सुदारुण अलङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपदेत्यसा भवेत् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 13 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।